अस्मद्गुरुभ्यो नमः। अस्मत्परमगुरुभ्यो नमः। अस्मत्सर्वगुरुभ्यो नमः। श्रीमते रामानुजाय नमः। अस्मद्गुरुपरम्परायै नमो नमो नमः। श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिम्। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। अथ श्रीस्तुतिः। मानातीतप्रथितविभवाम् मानातीतप्रथितविभवां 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 मङ्गलं मङ्गलानां मङ्गलं मङ्गलानां मङ्गलं मङ्गलानां मङ्गलं मङ्गलानां मानातीतप्रथितविभवां मङ्गलं मङ्गलानां मानातीतप्रथितविभवां मङ्गलं मङ्गलानां मानातीतप्रथितविभवां मङ्गलं मङ्गलानां मानातीतप्रथितविभवां मङ्गलं मङ्गलानां वक्षः पीठीं मधुविजयिनो वक्षः पीठीं मधुविजयिनो वक्षः पीठीं मधुविजयिनो वक्षः पीठीं मधुविजयिनो भूषयन्तीं स्वकान्त्या भूषयन्तीं स्वकान्त्या भूषयन्तीं स्वकान्त्या भूषयन्तीं स्वकान्त्या वक्षः पीठीं मधुविजयिनो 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 भूषयन्तीं स्वकान्त्या मानातीतप्रथितविभवां मङ्गलं मङ्गलानां वक्षः पीठीं मधुविजयिनो भूषयन्तीं स्वकान्त्या मानातीतप्रथितविभवां मङ्गलं मङ्गलानां वक्षः पीठीं मधुविजयिनो भूषयन्तीं स्वकान्त्या मानातीतप्रथितविभवां मङ्गलं मङ्गलानां वक्षः पीठीं मधुविजयिनो भूषयन्तीं स्वकान्त्या प्रत्यक्षानुश्रविकमहिमा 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 प्रार्थिनीनां प्रजानां प्रार्थिनीनां प्रजानां प्रार्थिनीनां प्रजानां प्रार्थिनीनां प्रजानां प्रत्यक्षानुश्रविकमहिमां प्रार्थिनीनां प्रजानां प्रत्यक्षानुश्रविकमहिमा प्रत्यक्षानुश्रविकमहिम प्रार्थिनीनां प्रजानां प्रत्यक्षानुश्रविकमहिम प्रार्थिनीनां प्रजानां प्रत्यक्षानुश्रविकमहिम प्रार्थिनीनां प्रजानां प्रत्यक्षानुश्रविकमहिम प्रार्थिनीनां प्रजानां श्रेयो मूर्तिं श्रियमशरणः श्रेयो मूर्तिं श्रियमशरणः श्रेयो मूर्तिं श्रियमशरणः श्रेयो मूर्तिं श्रियमशरणः त्वां शरण्यां प्रपद्ये त्वां शरण्यां प्रपद्ये त्वां शरण्यां प्रपद्ये त्वां शरण्यां प्रपद्ये श्रेयो मूर्तिं श्रियमशरणस्त्वां शरण्यां प्रपद्ये श्रेयो मूर्तिं श्रियमशरणस्त्वां शरण्यां प्रपद्ये। श्रेयोमूर्तिं श्रियमशरणस्त्वां शरण्यां प्रपद्ये। श्रेयोमूर्तिं श्रियमशरणस्त्वां शरण्यां प्रपद्ये। प्रत्यक्षानुश्रविकमहिमप्रार्थिनीनां प्रजानां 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 श्रेयोमूर्तिं श्रियमशरणस्त्वां शरण्यां प्रपद्ये। मानातीतप्रथितविभवां मङ्गलं मङ्गलानां वक्षःपीठीं मधुविजयिनो भूषयन्तीं स्वकान्त्या प्रत्यक्षानुश्रविकमहिमप्रार्थिनीनां प्रजानां श्रेयोमूर्तिं श्रियमशरणस्त्वां शरण्यां प्रपद्ये। मानातीतप्रथितविभवां मङ्गलं मङ्गलानां वक्षःपीठीं मधुविजयिनो भूषयन्तीं स्वकान्त्या प्रत्यक्षानुश्रविकमहिमप्रार्थिनीनां प्रजानां श्रेयोमूर्तिं श्रियमशरणस्त्वां शरण्यां प्रपद्ये। मानातीतप्रथितविभवां मङ्गलं मङ्गलानां वक्षःपीठीं मधुविजयिनो भूषयन्तीं स्वकान्त्या प्रत्यक्षानुश्रविकमहिमप्रार्थिनीनां प्रजानां श्रेयोमूर्तिं श्रियमशरणस्त्वां शरण्यां प्रपद्ये। आविर्भावः कलशजलधौ। आविर्भावः कलशजलधौ। आविर्भावः कलशजलधौ। आविर्भावः कलशजलधौ। अध्वरे वापि यस्याः। अध्वरे वापि यस्याः। अध्वरे वापि यस्याः। अध्वरे वापि यस्याः। आविर्भावः कलशजलधावध्वरे वापि यस्याः। आविर्भावः कलशजलधावध्वरे वापि यस्याः। अध्वरे वापि यस्याः। आविर्भावः कलशजलधावध्वरे वापि यस्याः। आविर्भावः कलशजलधावध्वरे वापि यस्याः। स्थानं यस्याः सरसिजवनं। स्थानं यस्याः सरसिजवनं। स्थानं यस्याः सरसिजवनं। स्थानं यस्याः सरसिजवनं। विष्णुवक्षस्थलं वा। विष्णुवक्षस्थलं वा। विष्णुवक्षस्थलं वा। विष्णुवक्षस्थलं वा। स्थानं यस्याः सरसिजवनं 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 विष्णुवक्षस्थलं वा। आविर्भावः कलशजलधावध्वरे वापि यस्याः। स्थानं यस्याः सरसिजवनं विष्णुवक्षस्थलं वा। आविर्भावः कलशजलधावध्वरे वापि यस्याः। स्थानं यस्याः सरसिजवनं विष्णुवक्षस्थलं वा। आविर्भावः कलशजलधावध्वरे वापि यस्याः। स्थानं यस्याः सरसिजवनं विष्णुवक्षस्थलं वा। आविर्भावः कलशजलधावध्वरे वापि यस्याः। स्थानं यस्याः सरसिजवनं विष्णुवक्षस्थलं वा। भूमा यस्या भुवनमखिलं। भूमा यस्या भुवनमखिलं। भूमा यस्या भुवनमखिलं। भूमा यस्या भुवनमखिलं। देवि दिव्यं पदं वा। देवि दिव्यं पदं वा। देवि दिव्यं पदं वा। देवि दिव्यं पदं वा। भूमा यस्या भुवनमखिलं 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 देवि दिव्यं पदं वा। स्तोकप्रज्ञैरनवधिगुणा। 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 स्तूयसे सा कथं त्वं। स्तूयसे सा कथं त्वं। स्तूयसे सा कथं त्वं। स्तूयसे सा कथं त्वं। स्तोकप्रज्ञैरनवधिगुणा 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 स्तूयसे सा कथं त्वं। भूमा यस्या भुवनमखिलं देवि दिव्यं पदं वा। स्तोकप्रज्ञैरनवधिगुणा स्तूयसे सा कथं त्वं। भूमा यस्या भुवनमखिलं देवि दिव्यं पदं वा। स्तोकप्रज्ञैरनवधिगुणा स्तूयसे सा कथं त्वं। भूमा यस्या भुवनमखिलं देवि दिव्यं पदं वा। स्तोकप्रज्ञैरनवधिगुणा स्तूयसे सा कथं त्वं। भूमा यस्या भुवनमखिलं देवि दिव्यं पदं वा। स्तोकप्रज्ञैरनवधिगुणा स्तूयसे सा कथं त्वं। आविर्भावः कलशजलधावध्वरे वापि यस्याः। स्थानं यस्याः सरसिजवनं विष्णुवक्षस्थलं वा। भूमा यस्या भुवनमखिलं देवि दिव्यं पदं वा। स्तोकप्रज्ञैरनवधिगुणा स्तूयसे सा कथं त्वं। आविर्भावः कलशजलधावध्वरे वापि यस्याः। स्थानं यस्याः सरसिजवनं विष्णुवक्षस्थलं वा। भूमा यस्या भुवनमखिलं देवि दिव्यं पदं वा। स्तोकप्रज्ञैरनवधिगुणा स्तूयसे सा कथं त्वं। आविर्भावः कलशजलधावध्वरे वापि यस्याः। स्थानं यस्याः सरसिजवनं विष्णुवक्षस्थलं वा। भूमा यस्या भुवनमखिलं देवि दिव्यं पदं वा। स्तोकप्रज्ञैरनवधिगुणा स्तूयसे सा कथं त्वं। आविर्भावः कलशजलधावध्वरे वापि यस्याः। स्थानं यस्याः सरसिजवनं विष्णुवक्षस्थलं वा। भूमा यस्या भुवनमखिलं देवि दिव्यं पदं वा। स्तोकप्रज्ञैरनवधिगुणा स्तूयसे सा कथं त्वं। मानातीतप्रथितविभवां मङ्गलं मङ्गलानां। वक्षः पीठीं मधुविजयिनो भूषयन्तीं स्वकान्त्या। प्रत्यक्षानुश्रविकमहिमा प्रार्थिनीनां प्रजानां। श्रेयोमूर्तिं श्रियमशरणस्त्वां शरण्यां प्रपद्ये। आविर्भावः कलशजलधावध्वरे वापि यस्याः। स्थानं यस्याः सरसिजवनं विष्णुवक्षस्थलं वा। भूमा यस्या भुवनमखिलं देवि दिव्यं पदं वा। स्तोकप्रज्ञैरनवधिगुणा स्तूयसे सा कथं त्वं। मानातीतप्रथितविभवां मङ्गलं मङ्गलानां। वक्षः पीठीं मधुविजयिनो भूषयन्तीं स्वकान्त्या। प्रत्यक्षानुश्रविकमहिमा प्रार्थिनीनां प्रजानां। श्रेयोमूर्तिं श्रियमशरणस्त्वां शरण्यां प्रपद्ये। आविर्भावः कलशजलधावध्वरे वापि यस्याः। स्थानं यस्याः सरसिजवनं विष्णुवक्षस्थलं वा। भूमा यस्या भुवनमखिलं देवि दिव्यं पदं वा। स्तोकप्रज्ञैरनवधिगुणा स्तूयसे सा कथं त्वं। स्तोतव्यत्वं दिशति भवती। स्तोतव्यत्वं दिशति भवती। स्तोतव्यत्वं दिशति भवती। स्तोतव्यत्वं दिशति भवती। देहिभिस्तूयमाना। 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 स्तोतव्यत्वं दिशति भवती देहिभिस्तूयमाना। स्तोतव्यत्वं दिशति भवती देहिभिस्तूयमाना। स्तोतव्यत्वं दिशति भवती देहिभिस्तूयमाना। स्तोतव्यत्वं दिशति भवती देहिभिस्तूयमाना। तामेव त्वामनितरगतिः। तामेव त्वामनितरगतिः, तामेव त्वामनितरगतिः, तामेव त्वामनितरगतिः। स्तोतुमाशंसमानः। स्तोतुमाशंसमानः, स्तोतुमाशंसमानः, स्तोतुमाशंसमानः। तामेव त्वामनितरगतिस्तोतुमाशङ्कमातु स्तोतुमाशंसमानः। तामेव त्वामनितरगतिः स्तोतुमाशंसमानः। तामेव त्वामनितरगतिस्तोतुमाशंसमानः। Very good. तामेव त्वामनितरगतिस्तोतुमाशंसमानः। सिद्धारम्भः सकलभुवन। सिद्धारम्भः सकलभुवन, सिद्धारम्भः सकलभुवन, सिद्धारम्भः सकलभुवन। श्लाघनीयो भवेयम्। श्लाघनीयो भवेयं, श्लाघनीयो भवेयं, श्लाघनीयो भवेयं। सिद्धारम्भः सिद्धारम्भः सकलभुवनश्लाघनीयो भवेयम्। सिद्धारम्भः सकलभुवनश्लाघनीयो भवेयं। सिद्धारम्भः सकलभुवनश्लाघनीयो भवेयं। सिद्धारम्भः सकलभुवनश्लाघनीयो भवेयं। सेवापेक्षा तव चरणयोः। सेवापेक्षा तव चरणयोः, सेवापेक्षा तव चरणयोः, सेवापेक्षा तव चरणयोः। श्रेयसे कस्य न स्यात्। श्रेयसे कस्य न स्यात्, श्रेयसे कस्य न स्यात्, श्रेयसे कस्य न स्यात्। सेवापेक्षा तव चरणयोः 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 श्रेयसे कस्य न स्यात्। सिद्धारम्भः सकलभुवनश्लाघनीयो भवेयम्। सेवापेक्षा तव चरणयोस्तस्य श्रेयसे कस्य न स्यात्। सिद्धारम्भः सकलभुवनश्लाघनीयो भवेयं। सेवापेक्षा तव चरणयोः श्रेयसे कस्य न स्यात्। सिद्धारम्भः सकलभुवनश्लाघनीयो भवेयं। सेवापेक्षा तव चरणयोः श्रेयसे कस्य न स्यात्। सिद्धारम्भः सकलभुवनश्लाघनीयो भवेयं। सेवापेक्षा तव चरणयोः श्रेयसे कस्य न स्यात्। सिद्धारम्भः सकलभुवनश्लाघनीयो भवेयं। सेवापेक्षा तव चरणयोः श्रेयसे कस्य न स्यात्। स्तोतव्यत्वं दिशति भवती देहिभिस्तूयमाना। तामेव त्वामनितरगतिस्तोतुमाशंसमानः। सिद्धारम्भः सकलभुवनश्लाघनीयो भवेयम्। सेवापेक्षा तव चरणयोः श्रेयसे कस्य न स्यात्। स्तोतव्यत्वं दिशति भवती देहिभिस्तूयमाना। तामेव त्वामनितरगतिस्तोतुमाशंसमानः। सिद्धारम्भः सकलभुवनश्लाघनीयो भवेयं। सेवापेक्षा तव चरणयोः श्रेयसे कस्य न स्यात्। स्तोतव्यत्वं दिशति भवती देहिभिस्तूयमाना। तामेव त्वामनितरगतिस्तोतुमाशंसमानः। सिद्धारम्भः सकलभुवनश्लाघनीयो भवेयं। सेवापेक्षा तव चरणयोः श्रेयसे कस्य न स्यात्। मानातीतप्रथितविभवां मङ्गलं मङ्गलानां वक्षः पीठीं मधुविजयिनो भूषयन्तीं स्वकान्त्या। प्रत्यक्षानुश्रविकमहिमप्रार्थिनीनां प्रजानां श्रेयोमूर्तिं श्रियमशरणस्त्वां शरण्यां प्रपद्ये। आविर्भावः कलशजलधावध्वरेवापि यस्याः स्थानं यस्याः सरसिजवनं विष्णुवक्षस्थलं वा। भूमा यस्या भुवनमखिलं देवि दिव्यं पदं वा। स्तोतप्रज्ञैरनवधिगुणास्तूयसे सा कथं त्वं। स्तोकप्रज्ञैरनवधिगुणास्तूयसे सा कथं त्वं। स्तोतव्यत्वं दिशति भवती देहिभिस्तूयमाना तामेव त्वामनितरगतिस्तोतुमाशंसमानः सिद्धारम्भः सकलभुवनश्लाघनीयो भवेयं सेवापेक्षा तव चरणयोः श्रेयसेकस्य न स्यात्। यत्सङ्कल्पाद् भवति कमले। यत्सङ्कल्पाद् भवति कमले। यत्सङ्कल्पाद् भवति कमले। यत्सङ्कल्पाद् भवति कमले। यत्र देहिन्यमीषाम्। यत्र देहिन्यमीषाम्। यत्र देहिन्यमीषाम्। यत्र देहिन्यमीषाम्। यत्सङ्कल्पाद् भवति कमले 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 यत्र देहिन्यमीषाम्। जन्मस्थेम प्रलयरचना। जन्मस्थेम प्रलयरचना। जन्मस्थेम प्रलयरचना। जन्मस्थेम प्रलयरचना। जङ्गमा जङ्गमानां। जङ्गमा जङ्गमानां। जङ्गमा जङ्गमानां। जङ्गमा जङ्गमानां। जन्मस्थेम प्रलयरचना जङ्गमा जङ्गमानां। जन्मस्थेम प्रलयरचना जङ्गमा जङ्गमानां। जन्मस्थेम प्रलयरचना जङ्गमा जङ्गमानां। जन्मस्थेम प्रलयरचना जङ्गमा जङ्गमानां। Very good. यत्सङ्कल्पाद् भवति कमले यत्र देहिन्यमीषां। जन्मस्थेम प्रलयरचना जङ्गमा जङ्गमानां। यत्सङ्कल्पाद् भवति कमले यत्र देहिन्यमीषां। जन्मस्थेम प्रलयरचना जङ्गमा जङ्गमानां। यत्सङ्कल्पाद् भवति कमले यत्र देहिन्यमीषां। जन्मस्थेम प्रलयरचना जङ्गमा जङ्गमानां। यत्सङ्कल्पाद् भवति कमले यत्र देहिन्यमीषां। जन्मस्थेम प्रलयरचना जङ्गमा जङ्गमानां। तत्कल्याणं किमपि यमिनां। तत्कल्याणं किमपि यमिनां। तत्कल्याणं किमपि यमिनां। तत्कल्याणं किमपि यमिनां। एकलक्ष्यं समाधौ। एकलक्ष्यं समाधौ। एकलक्ष्यं समाधौ। एकलक्ष्यं समाधौ। तत्कल्याणं किमपि यमिनामेकलक्ष्यं समाधौ। तत्कल्याणं किमपि यमिनामेकलक्ष्यं समाधौ। तत्कल्याणं किमपि यमिनाम् एकलक्ष्यं समाधौ। तत्कल्याणं किमपि यमिनाम् एकलक्ष्यं समाधौ। पूर्णं तेजस्फुरति भवति। पूर्णं तेजस्फुरति भवति। पूर्णं तेजस्फुरति भवति। पूर्णं तेजस्फुरति भवति। पादलाक्षारसाङ्कम्। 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 पूर्णं तेजस्फुरति भवति पादलाक्षारसाङ्कम्। पूर्णं तेजस्फुरति भवति पादलाक्षारसाङ्कम्। पूर्णं तेजस्फुरति भवति पादलाक्षारसाङ्कम्। पूर्णं तेजस्फुरति भवति पादलाक्षारसाङ्कम्। Very good. तत्कल्याणं किमपि भवति यमिनामेकलक्ष्यं समाधौ। पूर्णं तेजस्फुरति भवति पादलाक्षारसाङ्कम्। तत्कल्याणं किमपि यमिनामेकलक्ष्यं समाधौ। पूर्णं तेजस्फुरति भवति पादलाक्षारसाङ्कम्। तत्कल्याणं किमपि यमिनामेकलक्ष्यं समाधौ। पूर्णं तेजस्फुरति भवति पादलाक्षारसाङ्कम्। तत्कल्याणं किमपि यमिनाम् एकलक्ष्यं समाधौ। पूर्णं तेजस्फुरति भवति पादलाक्षारसाङ्कम्। यत्सङ्कल्पाद् भवति कमले यत्र देहिन्यमीषां। जन्मस्थेम प्रलयरचना जङ्गमा जङ्गमानां। तत्कल्याणं किमपि यमिनामेकलक्ष्यं समाधौ। पूर्णं तेजस्फुरति भवति पादलाक्षारसाङ्कम्। यत्सङ्कल्पाद् भवति कमले यत्र देहिन्यमीषां। जन्मस्थेम प्रलयरचना जङ्गमाजङ्गमानां तत्कल्याणं किमपि यमिनामेकलक्ष्यं समाधौ पूर्णं तेजस्फुरति भवति पादलाक्षारसाङ्कं यत्सङ्कल्पात् भवति कमले यत्र देहे यमीषां जन्मस्थेम प्रलयरचना जङ्गमाजङ्गमानां तत्कल्याणं किमपि यमिनामेकलक्ष्यं समाधौ पूर्णं तेजस्फुरति भवति पादलाक्षारसाङ्कम् यत्सङ्कल्पात् भवति कमले यत्र देहिन्यमीषां जन्मस्थेम प्रलयरचना जङ्गमाजङ्गमानां तत्कल्याणं किमपि यमिनामेकलक्ष्यं समाधौ पूर्णं तेजस्फुरति भवति पादलाक्षा रसाङ्कं मानातीत मानातीतप्रथितविभवां मङ्गलं मङ्गलानां वक्षः पीठीं मधुविजयिनो भूषयन्तीं स्वकान्त्या प्रत्यक्षानुश्रविकमहिमा महिमप्रार्थिनीनां प्रजानां श्रेयोमूर्तिं श्रियमशरणस्त्वां मानातीतप्रथितविभवां मङ्गलं मङ्गलानां वक्षः पीठीं मधुविजयिनो भूषयन्तीं स्वकान्त्या प्रत्यक्षानुश्रविकमहिमप्रार्थिनीनां प्रजानां श्रेयोमूर्तिं श्रियमशरणस्त्वां शरण्यां प्रपद्ये। आविर्भावः कलशजलधावध्वरेवापि यस्याः स्थानं यस्याः सरसिजवनं विष्णुवक्षस्थलं वा भूमा यस्या भुवनमखिलं देवि दिव्यं पदं वा स्तोतप्रज्ञैरनवधिगुणा स्तूयसे सा कथं त्वं स्तोतव्यत्वं दिशति भवती देहिभिस्तूयमाना तामेव त्वामनितरगतिस्तोतुमाशंसमानः सिद्धारम्भः सकलभुवनश्लाघनीयो भवेयं सेवापेक्षा तव चरणयोः श्रेयसे कस्य न स्यात्। यत्सङ्कल्पात् भवति कमले यत्र देहिन्यमीषां जन्मस्थेम प्रलयरचना जङ्गमाजङ्गमानां तत्कल्याणं किमपि यमिनामेकलक्ष्यं समाधौ पूर्णं तेजस्फुरति भवति पादलाक्षारसाङ्कम्। निष्प्रत्यूहप्रणयघटितं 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 देवि नित्यानपायं देवि नित्यानपायं देवि नित्यानपायं देवि नित्यानपायं निष्प्रत्यूहप्रणयघटितं देवि नित्यानपायं निष्प्रत्यूहप्रणयघटितं देवि नित्यानपायं निष्प्रत्यूहप्रणयघटितं देवि नित्यानपायं निष्प्रत्यूहप्रणयघटितं देवि नित्यानपायं। विष्णुस्त्वं चेत्यनवधिगुणं विष्णुस्त्वं चेत्यनवधिगुणं विष्णुस्त्वं चेत्यनवधिगुणं विष्णुस्त्वं चेत्यनवधिगुणं द्वन्द्वमन्योन्यलक्ष्यं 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 विष्णुस्त्वं चेत्यनवधिगुणं द्वन्द्वमन्योन्यलक्ष्यं विष्णुस्त्वं चेत्यनवधिगुणं द्वन्द्वमन्योन्यलक्ष्यं विष्णुस्त्वं चेत्यनवधिगुणं द्वन्द्वमन्योन्यलक्ष्यं विष्णुस्त्वं चेत्यनवधिगुणं द्वन्द्वमन्योन्यलक्ष्यं। निष्प्रत्यूहप्रणयघटितं देवि नित्यानपायं विष्णुस्त्वं चेत्यनवधिगुणं द्वन्द्वमन्योन्यलक्ष्यं निष्प्रत्यूहप्रणयघटितं देवि नित्यानपायं विष्णुस्त्वं चेत्यनवधिगुणं द्वन्द्वमन्योन्यलक्ष्यं निष्प्रत्यूहप्रणयघटितं देवि नित्यानपायं विष्णुस्त्वं चेत्यनवधिगुणं द्वन्द्वमन्योन्यलक्ष्यं निष्प्रत्यूहप्रणयघटितं देवि नित्यानपायं विष्णुस्त्वं चेत्यनवधिगुणं द्वन्द्वमन्योन्यलक्ष्यं। शेषश्चित्तं विमलमनसां शेषश्चित्तं विमलमनसां शेषश्चित्तं विमलमनसां शेषश्चित्तं विमलमनसां। मौळयश्च श्रुतीनां। मौळयश्च श्रुतीनां। मौळयश्च श्रुतीनां। मौळयश्च श्रुतीनां। शेषश्चित्तं विमलमनसां मौळयश्च श्रुतीनां। शेषश्चित्तं विमलमनसां मौळयश्च श्रुतीनां। शेषश्चित्तं विमलमनसां मौळयश्च श्रुतीनां। शेषश्चित्तं विमलमनसां मौळयश्च श्रुतीनां। सम्पद्यन्ते विहरणविधौ। सम्पद्यन्ते विहरणविधौ। सम्पद्यन्ते विहरणविधौ। सम्पद्यन्ते विहरणविधौ। यस्य शय्याविशेषाः। यस्य शय्याविशेषाः। यस्य शय्याविशेषाः। यस्य शय्याविशेषाः। सम्पद्यन्ते विहरणविधौ यस्य शय्याविशेषाः। सम्पद्यन्ते विहरणविधौ यस्य शय्याविशेषाः। सम्पद्यन्ते विहरणविधौ यस्य शय्याविशेषाः। सम्पद्यन्ते विहरणविधौ यस्य शय्याविशेषाः। शेषश्चित्तं विमलमनसां मौळयश्च श्रुतीनां। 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 सम्पद्यन्ते विहरणविधौ यस्य शय्याविशेषाः। निष्प्रत्यूहप्रणयघटितं देवि नित्यानपायं विष्णुस्त्वञ्चेत्यनवधिगुणं द्वन्द्वमन्योन्यलक्ष्यं। शेषश्चित्तं विमलमनसां मौळयश्च श्रुतीनां। सम्पद्यन्ते विहरणविधौ यस्य शय्याविशेषाः। निष्प्रत्यूहप्रणयघटितं देवि नित्यानपायं विष्णुस्त्वं चेत्यनवधिगुणं द्वन्द्वमन्योन्यलक्ष्यं। शेषश्चित्तं विमलमनसां मौळयश्च श्रुतीनां। सम्पद्यन्ते विहरणविधौ यस्य शय्याविशेषाः। निष्प्रत्यूहप्रणयघटितं देवि नित्यानपायं विष्णुस्त्वं चेत्यनवधिगुणं द्वन्द्वमन्योन्यलक्ष्यं। शेषश्चित्तं विमलमनसां मौळयश्च श्रुतीनां। सम्पद्यन्ते विहरणविधौ यस्य शय्याविशेषाः। उद्देश्यत्वं जननि भजत मानातीतप्रथितविभवां। मानातीतप्रथितविभवां मङ्गलं मङ्गलानां। वक्षः पीठीं मधुविजयिनो भूषयन्तीं स्वकान्त्या। प्रत्यक्षानुश्रविकमहिमा प्रार्थिनीनां प्रजानां। श्रेयोमूर्तिं श्रियमशरणस्त्वां शरण्यां प्रपद्ये। आविर्भावः कलशजलधावध्वरेवापि यस्याः। स्थानं यस्याः सरसिजवनं विष्णुवक्षस्थलं वा। भूमा यस्या भुवनमखिलं देवि दिव्यं पदं वा। स्तोतप्रज्ञैरनवधिगुणा स्तूयसे सा कथं त्वं। स्तोतव्यत्वं दिशति भवती देहिभिस्तूयमाना। तामेव त्वामनितरगतिस्तोतुमाशंसमानः। सिद्धारम्भः सकलभुवनश्लाघनीयो भवेयं। सेवापेक्षा तव चरणयोः श्रेयसे कस्य न स्यात्। यत्सङ्कल्पात् भवति कमले यत्र देहिन्यमीषां। जन्मस्थेम प्रलयरचना जङ्गमा जङ्गमानां। तत्कल्याणं किमपि यमिनामेकलक्ष्यं समाधौ। पूर्णं तेजस्फुरति भवती पादलाक्षारसाङ्गं। निष्प्रत्यूहप्रणयघटितं देवि नित्यानपायं विष्णुस्त्वं चेत्यनवधिगुणं द्वन्द्वमन्योन्यलक्ष्यं। शेषश्चित्तं विमलमनसां मौळयश्च श्रुतीनां। सम्पद्यन्ते विहरणविधौ यस्य शय्याविशेषाः। उद्देश्यत्वं जननि भजतोः। उद्देश्यत्वं जननि भजतोः। उद्देश्यत्वं जननि भजतोः। उद्देश्यत्वं जननि भजतोः। उज्झितोपाधिगन्धम्। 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 उद्देश्यत्वं जननि भवतोरुज्झितोपाधिगन्धम्। उद्देश्यत्वं जननि भजतोरुज्झितोपाधिगन्धम्। उद्देश्यत्वं जननि भजतो रुज्झितोपाधिगन्धम्। उद्देश्यत्वं जननि भजतो रुज्झितोपाधिगन्धम्। प्रत्यग्रूपे हविषि युवयोः। प्रत्यग्रूपे हविषि युवयोः। प्रत्यग्रूपे हविषि युवयोः। प्रत्यग्रूपे हविषि युवयोः। एकशेषित्वयोगात्। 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 प्रत्यग्रूपे हविषि युवयोरेकशेषित्वयोगात्। प्रत्यग्रूपे हविषि युवयोरेकशेषित्वयोगात्। प्रत्यग्रूपे हविषि युवयोरेकशेषित्वयोगात्। प्रत्यग्रूपे हविषि युवयोरेकशेषित्वयोगात्। शेषश्चित् उद्देश्यत्वं जननि भजतो रुज्झितोपाधिगन्धम्। उज्झितोपाधिगन्धम्। प्रत्यग्रूपे हविषि युवयोरेकशेषित्वयोगात्। उद्देश्यत्वं जननि भजतो रुज्झितोपाधिगन्धम्। प्रत्यग्रूपे हविषि युवयोरेकशेषित्वयोगात्। उद्देश्यत्वं जननि भजतो रुज्झितोपाधिगन्धम्। प्रत्यग्रूपे हविषि युवयोरेकशेषित्वयोगात्। उद्देश्यत्वं जननि भजतो रुज्झितोपाधिगन्धम्। प्रत्यग्रूपे हविषि युवयोरेकशेषित्वयोगात्। पद्मे पत्युस्तव च निगमैः। पद्मे पत्युस्तव च निगमैः। पद्मे पत्युस्तव च निगमैः। पद्मे पत्युस्तव च निगमैः। नित्यमन्विष्यमाणो। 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 पद्मे पत्युस्तव च निगमैर्नित्यमन्विष्यमाणो। पद्मे पत्युस्तव च निगमैर्नित्यमन्विष्यमाणो। पद्मे पत्युस्तव च निगमैर्नित्यमन्विष्यमाणो। पद्मे पत्युस्तव च निगमैर्नित्यमन्विष्यमाणो। Very good. नावच्छेदं भजति महिमा। नावच्छेदं भजति महिमा। नावच्छेदं भजति महिमा। नावच्छेदं भजति महिमा। नर्तयन्मानसन्नः। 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 नावच्छेदं भजति महिमा नर्तयन्मानसन्नः। नावच्छेदं भजति महिमा नर्तयन्मानसन्नः। नावच्छेदं भजति महिमा नर्तयन्मानसन्नः। नावच्छेदं भजति महिमा नर्तयन्मानसन्नः। पद्मे पत्युस्तव च निगमैर्नित्यमन्विष्यमाणो। नावच्छेदं भजति महिमा नर्तयन्मानसेनः। पद्मे पत्युस्तव च निगमैर् पद्मे पत्युस्तव च निगमैर्नित्यमन्विष्यमाणो। नावच्छेदं भजति महिमा नर्तयन्मानसन्नः। पद्मे पत्युस्तव च निगमैर्नित्यमन्विष्यमाणो। नावच्छेदं भजति महिमा नर्तयन्मानसन्नः। पद्मे पत्युस्तव च निगमैर्नित्यमन्विष्यमाणो। नावच्छेदं भजति महिमा नर्तयन्मानसन्नः। उद्देश्यत्वं जननि भजतो रुज्झितोपाधिगन्धम्। प्रत्यग्रूपे हविषि युवयोरेकशेषित्वयोगात्। पद्मे पत्युस्तव च निगमैर्नित्यमन्विष्यमाणो। नावच्छेदं भजति महिमा नर्तयन्मानसन्नः। उद्देश्यत्वं जननि भजतो रुज्झितोपाधिगन्धम्। प्रत्यग्रूपे हविषि युवयोरेकशेषित्वयोगात्। पद्मे पत्युस्तव च निगमैर्नित्यमन्विष्यमाणो। नावच्छेदं भजति महिमा नर्तयन्मानसन्नः। उद्देश्यत्वं जननि भजतो रुज्झितोपाधिगन्धम्। प्रत्यग्रूपे हविषि युवयोरेकशेषित्वयोगात्। पद्मे पत्युस्तव च निगमैर्नित्यमन्विष्यमाणो। नावच्छेदं भजति महिमा नर्तयन्मानसन्नः। निष्प्रत्योः। निष्पत्यूहप्रणयघटितं देवि नित्यानपायं विष्णुस्त्वं चेत्यनवधिगुणं द्वन्द्वमन्योन्यलक्ष्यं शेषश्चित्तं विमलमनसां मौळयश्च श्रुतीनां सम्पद्यन्ते विहरणविधौ यस्य शय्याविशेषः विशेषाः। उद्देश्यत्वं जननि भजतो रुज्झितोपाधिगन्धं प्रत्यग्रूपे हविषि युवयोरेकशेषित्वयोगात् पद्मे पत्युस्तव च निगमैर्नित्यमन्विष्यमाणो नावच्छेदं भजति महिमा नर्तयन्मानसन्नः। पश्यन्तीषु श्रुतिषु परितः। पश्यन्तीषु श्रुतिषु परितः। पश्यन्तीषु श्रुतिषु परितः। पश्यन्तीषु श्रुतिषु परितः। सूरिवृन्देन सार्धं। सूरिवृन्देन सार्धं। सूरिवृन्देन सार्धं। सूरिवृन्देन सार्धं। पश्यन्तीषु श्रुतिषु परितः सूरिवृन्देन सार्धं। पश्यन्तीषु श्रुतिषु परितः सूरिवृन्देन सार्धं। Yes. पश्यन्तीषु श्रुतिषु परितः सूरिवृन्देन सार्धं। पश्यन्तीषु श्रुतिषु परितः सूरिवृन्देन सार्धं। मध्ये कृत्य त्रिगुणफलकम्। मध्ये कृत्य त्रिगुणफलकं। मध्ये कृत्य त्रिगुणफलकं। मध्ये कृत्य त्रिगुणफलकं। निर्मितस्थानभेदम्। निर्मितस्थानभेदं। निर्मितस्थानभेदं। निर्मितस्थानभेदम्। मध्ये कृत्य त्रिगुणफलकं निर्मितस्थानभेदम्। मध्ये कृत्य त्रिगुणफलकं निर्मितस्थानभेदं। मध्ये कृत्य त्रिगुणफलकं निर्मितस्थानभेदं। मध्ये कृत्य त्रिगुणफलकं निर्मितस्थानभेदम्। विश्वाधीशप्रणयिनि सदा। विश्वाधीशप्रणयिनि सदा। विश्वाधीशप्रणयिनि सदा। विश्वाधीशप्रणयिनि सदा। बिभ्रमद्यूतवृत्तौ। विभ्रमद्यूतवृत्तौ। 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 विश्वाधीशप्रणयिनि सदा विभ्रमद्यूतवृत्तौ। विश्वाधीशप्रणयिनि सदा विभ्रमद्यूतवृत्तौ। विश्वाधीशप्रणयिनि सदा विभ्रमद्यूतवृत्तौ। विश्वाधीशप्रणयिनि सदा विभ्रमद्यूतवृत्तौ। ब्रह्मेशाद्या दधति युवयोः। ब्रह्मेशाद्या दधति युवयोः। ब्रह्मेशाद्या दधति युवयोः। ब्रह्मेशाद्या दधति युवयोः। अक्षशारप्रचारम्। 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 ब्रह्मेशाद्या दधति युवयोरक्षशारप्रचारम्। ब्रह्मेशाद्या दधति युवयोरक्षशारप्रचारम्। ब्रह्मेशाद्या दधति युवयोरक्षशारप्रचारम्। ब्रह्मेशाद्या दधति युवयोरक्षशारप्रचारम्। विश्वाधीशप्रणयिनि सदा विभ्रमद्यूतवृत्तौ। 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 ब्रह्मेशाद्या दधति युवयोरक्षशारप्रचारम्। पश्यन्तीषु श्रुतिषु परितः सूरिवृन्देन सार्धं। मध्ये कृत्य त्रिगुणफलकं निर्मितस्थानभेदम्। विश्वाधीशप्रणयिनि सदा बिभ्रमद्यूतवृत्तौ। ब्रह्मेशाद्या दधति युवयोरक्षशारप्रचारम्। पश्यन्तीषु श्रुतिषु परितः सूरिवृन्देन सार्धं। मध्ये कृत्य त्रिगुणफलकं निर्मितस्थानभेदम्। विश्वाधीशप्रणयिनि सदा विभ्रमद्यूतवृत्तौ। ब्रह्मेशाद्या दधति युवयोरक्षशारप्रचारम्। पश्यन्तीषु श्रुतिषु परितः सूरिवृन्देन सार्धं मध्ये कृत्य त्रिगुणफलकं निर्मितस्थानभेदं विश्वाधीशप्रणयिनि सदा विभ्रमद्यूतवृत्तौ ब्रह्मेशाद्या दधति उभयो रक्षसारप्रचारम्। उद्देश्यत्वं जननि भजतो रुज्झितोपाधिगन्धं प्रत्यग्रूपे हविषि युवयोरेकशेषित्वयोगात् पद्मे पत्युस्तव च निगमैर्नित्यमन्विष्यमाणो नावच्छेदं भजति महिमा नर्तयन्मानसन्नः। पश्यन्तीषु श्रुतिषु परितः सूरिवृन्देन सार्धं मध्ये कृत्य त्रिगुणफलकं निर्मितस्थानभेदं विश्वाधीशप्रणयिनि सदा विभ्रमद्यूतवृत्तौ ब्रह्मेशाद्या दधति युवयोरेकशेषित्वयो अक्षसारप्रचारम्। अस्येशाना त्वमसि जगतः। अस्येशाना त्वमसि जगतः। अस्येशाना त्वमसि जगतः। अस्येशाना त्वमसि जगतः। संश्रयन्ती मुकुन्दम्। संश्रयन्तीं मुकुन्दम्। संश्रयन्तीं मुकुन्दम्। संश्रयन्ती मुकुन्दम्। संश्रयन्ती मुकुन्दम्। अस्येशाना त्वमसि जगतः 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 संश्रयन्ती मुकुन्दम्। लक्ष्मीः पद्मा जलधितनया। लक्ष्मीः पद्मा जलधितनया। लक्ष्मीः पद्मा जलधितनया। लक्ष्मीः पद्मा जलधितनया। विष्णुपत्नीन्दिरेति। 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 लक्ष्मीः पद्मा जलधितनया विष्णुपत्नीन्दिरेति। लक्ष्मीः पद्मा जलधितनया विष्णुपत्नीन्दिरेति। लक्ष्मीः पद्मा जलधितनया विष्णुपत्नीन्दिरेति। लक्ष्मीः पद्मा जलधितनया विष्णुपत्नीन्दिरेति। अस्येशाना त्वमसि जगतः संश्रयन्ती मुकुन्दम्। लक्ष्मीः पद्मा जलधितनया विष्णुपत्नीन्दिरेति। अस्येशाना त्वमसि जगतः संश्रयन्ती मुकुन्दम्। लक्ष्मीः पद्मा जलधितनया विष्णुपत्नीन्दिरेति। अस्येशाना त्वमसि जगतः संश्रयन्ती मुकुन्दम्। लक्ष्मीः पद्मा जलधितनया विष्णुपत्नीन्दिरेति। अस्येशाना त्वमसि जगतः संश्रयन्ती मुकुन्दम्। लक्ष्मीः पद्मा जलधितनया विष्णुपत्नीन्दिरेति। यन्नामानि श्रुतिपरिपणान्। यन्नामानि श्रुतिपरिपणान्। यन्नामानि श्रुतिपरिपणानि। यन्नामानि श्रुतिपरिपणानि। यन्नामानि श्रुतिपरिपणानि। यन्नामानि श्रुतिपरिपणानि। एवमावर्तयन्तो। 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 यन्नामानि श्रुतिपरिपणान्येवमावर्तयन्तो। यन्नामानि श्रुतिपरिपणान्येवमावर्तयन्तो। यन्नामानि श्रुतिपरिपणान्येवमावर्तयन्तो। यन्नामानि श्रुतिपरिपणान्येवमावर्तयन्तो। नावर्तन्ते दुरितपवनप्रेरिते। नावर्तन्ते दुरितपवन। नावर्तन्ते दुरितपवन। नावर्तन्ते दुरितपवन। नावर्तन्ते दुरितपवन। प्रेरिते जन्मचक्रे। प्रेरिते जन्मचक्रे। प्रेरिते जन्मचक्रे। नावर्तन्ते दुरितपवनप्रेरिते जन्मचक्रे। नावर्तन्ते दुरितपवनप्रेरिते जन्मचक्रे। नावर्तन्ते दुरितपवनप्रेरिते जन्मचक्रे। नावर्तन्ते दुरितपवनप्रेरिते जन्मचक्रे। यन्नामानि श्रुतिपरिपणान्येवमावर्तयन्तो। नावर्तन्ते दुरितपवनप्रेरिते जन्मचक्रे। यन्नामानि श्रुतिपरिपणान्येवमावर्तयन्तो। अणान्येवमावर्तयन्तो नावर्तन्ते दुरितपवनप्रेरिते जन्मचक्रे। यन्नामानि श्रुतिपरिपणान्येवमावर्तयन्तो नावर्तन्ते दुरितपवनप्रेरिते जन्मचक्रे। यन्नामानि श्रुतिपरिपणान्येवमावर्तयन्तो नावर्तन्ते दुरितपवनप्रेरिते जन्मचक्रे। अस्येशाना त्वमसि जगतः समुश्रयन्ती मुकुन्दं लक्ष्मीः पद्मा जलधिजनया विष्णुपत्नीन्दिरेति। यन्नामानि श्रुतिपरिपणान्येवमावर्तयन्तो नावर्तन्ते दुरितपवनप्रेरिते जन्मचक्रे। अस्येशाना त्वमसि जगतः संश्रयन्ती मुकुन्दं लक्ष्मीः पद्मा जलधिजनया विष्णुपत्नीन्दिरेति। यन्नामानि श्रुतिपरिपणान्येवमावर्तयन्तो नावर्तन्ते दुरितपवनप्रेरिते जन्मचक्रे। अस्येशाना त्वमसि जगतः संश्रयन्ती मुकुन्दं लक्ष्मीः पद्मा जलधितनया विष्णुपत्नीन्दिरेति। यन्नामानि श्रुतिपरिपणान्येवमावर्तयन्तो नावर्तन्ते दुरितपवनप्रेरिते जन्मचक्रे। उद्देश्यत्वं जननि भजतो रुज्झितोपाधिगन्धं प्रत्यग्रूपे हविषि युवयोरेकशेषित्वयोगात्। पद्मे पत्युस्तव च निगमैर्नित्यमन्विष्यमाणो नावच्छेदं भजति महिमा नर्तयन्मानसन्नः। पश्यन्ति शुश्रुतिषु परितः सूरिवृन्देन सार्धं मध्ये कृत्य त्रिगुणफलकं निर्मितस्थानभेदं विश्वाधीशप्रणयिनि सदा बिभ्रमद्यूतवृत्तौ ब्रह्मेशाद्या दधति युवयोर् अक्षसारप्रचारम्। अस्येशाना त्वमसि जगतः संश्रयन्ती मुकुन्दं लक्ष्मीः पद्मा जलधितनया विष्णुपत्नीन्दिरेति। यन्नामानि श्रुतिपरिपणान्येवमावर्तयन्तो नावर्तन्ते दुरितपवनप्रेरिते जन्मचक्रे। त्वामेवाहुः कतिचिदपरे त्वामेवाहुः कतिचिदपरे त्वामेवाहुः कतिचिदपरे। त्वत्प्रियं लोकनाथं त्वत्प्रियं लोकनाथं त्वत्प्रियं लोकनाथं त्वत्प्रियं लोकनाथं। त्वामेवाहुः कतिचिदपरे त्वत्प्रियं लोकनाथं त्वामेवाहुः कतिचिदपरे त्वत्प्रियं लोकनाथं त्वामेवाहुः कतिचिदपरे त्वत्प्रियं लोकनाथं त्वामेवाहुः कतिचिदपरे त्वत्प्रियं लोकनाथं। किं तैरन्तः कलहमनिलैः किं तैरन्तः कलहमलिनैः किं तैरन्तः कलहमनिलैः किं तैरन्तः कलहमलिनैः किं तैरन्तः कलहमलिनैः किं तैरन्तः कलहमलिनैः किं तैरन्तः कलहमलिनैः। किञ्चिदुत्तीर्यमग्नैः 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 किञ्चिदुत्तीर्यमग्नैः। किं तैरन्तः कलहमलिनैः किञ्चिदुत्तीर्यमग्नैः किं तैरन्तः कलहमलिनैः किञ्चिदुत्तीर्यमग्नैः किं तैरन्तः कलहमलिनैः किञ्चिदुत्तीर्यमग्नैः। किं तैरन्तैः कलहमलिनैः अन्तःकलहमलिनैर्किञ्चिदुत्तीर्यमग्नैः मलिनैः किञ्चित् किं तैरन्तः कलहमलिनैः किञ्चिदुत्तीर्यमग्नैः किं तैरन्तैः कलहमलिनैः किञ्चिदुत्तीर्यमग्नैः किं तैरन्तैः कलहमलिनैः किं तैरन्तैः कलहमलिनैः किञ्चिदुत्तीर्यमग्नैः किं तैरन्तः कलहमलिनैर्किञ्चिदुत्तीर्यमग्नैः। मलिनैः किञ्चिदुत्तीर्यमग्नैः। त्वत्सम्प्रीत्यै विहरति हरौ। त्वत्सम्प्रीत्यै विहरति हरौ। वाह। त्वत्सम्प्रीत्यै विहरति हरौ। त्वत्सम्प्रीत्यै विहरति हरौ। सम्मुखीनां श्रुतीनां। सम्मुखीनां श्रुतीनां। सम्मुखीनां श्रुतीनां। सम्मुखीनां श्रुतीनां। त्वत्सम्प्रीत्यै विहरति हरौ सम्मुखीनां श्रुतीनां। त्वत्सम्प्रीत्यै विहरति हरौ सम्मुखीनां श्रुतीनां। Good. त्वत्सम्प्रीत्यै विहरति हरौ सम्मुखीनां श्रुतीनां। त्वत्सम्प्रीत्यै विहरति हरौ सम्मुखीनां श्रुतीनां। भावारूढौ भगवति युवां दम्पती दैवतं नः। भावारूढो भगवति युवां दम्पती दैवतं नः। भावारूढो भगवति युवां दम्पती दैवतं नः। भावारूढो भगवति युवां दम्पती दैवतं नः। त्वत्सम्प्रीत्यै विहरति हरौ सम्मुखीनां श्रुतीनां। भावारूढौ भगवति युवां दम्पती दैवतं नः। त्वत्सम्प्रीत्यै विहरति हरौ सम्मुखीनां श्रुतीनां। भावारूढौ भगवति युवां दम्पती दैवतं नः। Good. त्वत्सम्प्रीत्यै विहरति हरौ सम्मुखीनां श्रुतीनां। भावारूढौ भगवति युवां दम्पती दैवतं नः। त्वत्सम्प्रीत्यै विहरति हरौ सम्मुखीनां श्रुतीनां। भावारूढौ भगवति युवां दम्पती दैवतं नः। त्वामेवाहुः कतिचिदपरे त्वत्प्रियं लोकनाथं। किन्तैरन्तः कलहमलिनैः किञ्चिदुत्तीर्यमग्नैः। त्वत्सम्प्रीत्यै विहरति हरौ सम्मुखीनां श्रुतीनां। भावारूढौ भगवति युवां दम्पती दैवतं नः। त्वामेवाहुः कतिचिदपरे त्वत्प्रियं लोकनाथं। किं तैरन्तः कलहमलिनैर्किञ्चिदुत्तीर्यमग्नैः। त्वत्सम्प्रीत्यै विहरति हरौ सम्मुखीनां श्रुतीनां। भावारूढौ भगवति युवां दम्पती दैवतं नः। त्वामेवाहुः कतिचिदपरे त्वत्प्रियं लोकनाथं। किं तैरन्तः कलहमलिनैः किञ्चिदुत्तीर्यमग्नैः। त्वत्सम्प्रीत्यै विहरति हरौ सम्मुखीनां श्रुतीनां। भावारूढौ भगवति युवां दम्पती दैवतं नः। त्वामेवाहुः उद्देश्यत्वं जननि भजतो उद्देश्यत्वं जननि भजतो रुच्छितोपाधिगन्धं। प्रत्यग्रूपे हविषि युवयोरेकशेषित्वयोगात्। पद्मे पत्युस्तव च निगमैर्नित्यमन्विष्यमाणो नावच्छेदं भजति महिमा नर्तयन्मानसन्नः। पश्यन्तीषु श्रुतिषु परितः सूनिवृन्देन सार्धं। मध्ये कृत्य त्रिगुणफलकं निर्मितस्थानभेदं। विश्वाधीशप्रणयिनि सदा विभ्रमद्यूतवृत्तौ। ब्रह्मेशाद्यादधिति युवयोर् अक्षसारप्रचारम्। अस्येषानात्त्वमसि जगतः संश्रयन्ती मुकुन्दं। लक्ष्मीः पद्मा जलधितनया विष्णुपत्नीन्दिरेति। यन्नामानि श्रुतिपरिपणान्येवमावर्तयन्तो नावर्तन्ते दुरितपवनप्रेरिते जन्मचक्रे। त्वामेवाहुः कतिचिदपरे त्वत्प्रियं लोकनाथं। किं तैरन्तः कलहमलिनैः किञ्चिदुत्तीर्यमग्नैः। त्वत्सम्प्रीत्यै विहरति हरौ सम्मुखीनां श्रुतीनां। भावारूढौ भगवति युवां दम्पती दैवतं नः। आपन्नार्तिप्रशमनविधौ। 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 बद्धदीक्षस्य विष्णोः। बद्धदीक्षस्य विष्णोः। बद्धदीक्षस्य विष्णोः। बद्धदीक्षस्य विष्णोः। आपन्नार्तिप्रशमनविधौ बद्धदीक्षस्य विष्णोः। आपन्नार्तिप्रशमनविधौ बद्धदीक्षस्य विष्णोः। आपन्नार्तिप्रशमनविधौ बद्धदीक्षस्य विष्णोः। आपन्नार्तिप्रशमनविधौ बद्धदीक्षस्य विष्णोः। आचख्युस्त्वां प्रियसहचरीम्। आचख्युस्त्वां प्रियसहचरी। आचख्युस्त्वां प्रियसहचरीम्। प्रियसहचरीम्। आचख्युस्त्वां प्रियसहचरीम्। आचख्युस्त्वां प्रियसहचरीम्। एकमत्योपपन्नाम्। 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 आचख्युस्त्वां प्रियसहचरीमैकमत्योपपन्नाम्। आचख्युस्त्वां प्रियसहचरीमैकमत्योपपन्नाम्। आचख्युस्त्वां प्रियसहचरीमैकमत्योपपन्नाम्। आचख्युस्त्वां प्रियसहचरीमैकमत्योपपन्नाम्। आपन्नार्तिप्रशमनविधौ बद्धदीक्षस्य विष्णोः। आचख्युस्त्वां प्रियसहचरीमैकमत्योपपन्नाम्। आपन्नार्तिप्रशमनविधौ बद्धदीक्षस्य विष्णोः। आचख्युस्त्वां प्रियसहचरीमैकमत्योपपन्नाम्। आपन्नार्तिप्रशमनविधौ बद्धदीक्षस्य विष्णोः। आचख्युस्त्वां प्रियसहचरीमैकमत्योपपन्नाम्। मत्योपपन्नाम्। आचख्युस्त्वां प्रादुर्भावैरपि समतनुः। प्रादुर्भावैरपि समतनुः। प्रादुर्भावैरपि सनतनुः। प्रादुर्भावैरपि सनतनुः। प्राध्वमन्वीयसे त्वम्। प्राध्वमन्वीयसे त्वम्। प्राध्वमन्वीयसे त्वम्। प्राध्वमन्वीयसे त्वम्। प्रादुर्भावैरपि समतनुः प्राध्वमन्वीयसे त्वम्। प्रादुर्भावैरपि समतनुः प्राध्वमन्वीयसे त्वम्। प्रादुर्भावैरपि समतनुः प्राध्वमन्वीयसे त्वम्। प्रादुर्भावैरपि समतनुः प्राध्वमन्वीयसे त्वम्। दूरोत्क्षिप्तैरिव मधुरता। दूरोत्क्षिप्तैरिव मधुरता। दूरोत्क्षिप्तैरिव मधुरता। दूरोत्क्षिप्तैरिव मधुरता। दूरोत्क्षिप्तैरिव मधुरता। दुग्धराशेस्तरङ्गैः। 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 दूरोत्क्षिप्तैरिव मधुरता दुग्धराशेस्तरङ्गैः। दूरोत्क्षिप्तैरिव मधुरता दुग्धराशेस्तरङ्गैः। दूरोत्क्षिप्तैरिव मधुरता दुग्धराशेस्तरङ्गैः। दूरोत्क्षिप्तैरिव मधुरता दुग्धराशेस्तरङ्गैः। प्रादुर्भावैरपि समतनुः प्राध्वमन्वीयसे त्वम्। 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 दूरोत्क्षिप्तैरिव मधुरता दुग्धराशेस्तरङ्गैः। आपन्नार्तिप्रशमनविधौ बद्धदीक्षस्य विष्णोः। आचख्युस्त्वां प्रियसहचरीमी ऐकमत्योपपन्नाम्। प्रादुर्भावैरपि समतनुः प्राध्वमन्वीयसे त्वम्। दूरोत्क्षिप्तैरिव मधुरता दुग्धराशेस्तरङ्गैः। आपन्नार्तिप्रशमनविधौ बद्धदीक्षस्य विष्णोः। आचक्षुस्त्वां प्रियसहचरीमैकमत्योपपन्नां प्रादुर्भावैरपि समतनुः प्राध्वमन्वीयसे त्वं दूरोत्क्षिप्तैरिव मधुरता दुग्धराशेस्तरङ्गैः आपन्नार्तिप्रशमनविधौ बद्धदीक्षस्य विष्णोः। आचक्षुस्त्वां प्रियसहचरीमैकमत्योपपन्नां प्रादुर्भावैरपि समतनुः प्राध्वमन्वीयसे त्वं दूरोत्क्षिप्तैरिव मधुरता दुग्धराशेस्तरङ्गैः आपन्नार्तिप्रशमनविधौ बद्धदीक्षस्य विष्णोः। आचक्षुस्त्वां प्रियसहचरीमैकमत्योपपन्नां प्रादुर्भावैरपि समतनुः प्राध्वमन्वीयसे त्वं दूरोत्क्षिप्तैरिव मधुरता दुग्धराशेस्तरङ्गैः। उद्देश्यत्वं जननि भजतो रुज्झितोपाधिगन्धं प्रत्यग्रूपे हविषि युवयोरेकशेषित्वयोगात् पद्मे पत्युस्तव च निगमैर्नित्यमन्विष्यमाणो नावच्छेदं भजति महिमा नर्तयन्मानसन्नः। पश्यन्तीषु श्रुतिषु परितः सूरिबृन्देन सार्धं मध्ये कृत्य त्रिगुणफलकं निर्मितस्थानभेदं विश्वाधीशप्रणयिनि सदा बिभ्रमद्यूतवृत्तौ ब्रह्मेशाद्या दधति युवयोरक्षसारप्रचारम्। अस्येशाना त्वमसि जगतः संश्रयन्ती मुकुन्दं लक्ष्मीः पद्मा जलधितनया विष्णुपत्नीन्दिरेति यन्नामानि श्रुतिपरिमाणान्येवमावर्तयन्तो नावर्तन्ते दुरितपवनप्रेरिते जन्मचक्रे त्वामेवाहुः कतिचिदपरे त्वत्प्रियं लोकनाथं किं तैरन्तः कलहमलिनैः किञ्चिदुत्तीर्यमग्नैः त्वत्सम्प्रीत्यै विहरति हरौ सम्मुखीनां श्रुतीनां भावारूढौ भगवति युवां दम्पती दैवतं नः। आपन्नार्तिप्रशमनविधौ बद्धदीक्षस्य विष्णोः। आचक्षुस्त्वां प्रियसहचरीमैकमन्योपपन्नां प्रादुर्भावैरपि समतनुः प्राध्वमन्वीयसे त्वं दूरोत्क्षिप्तैरिव मधुरता दुग्धराशेस्तरङ्गैः मानातीतप्रथितविभवां मङ्गलं मङ्गलानां वक्षः पीठीं मधुविजयिनो भूषयन्तीं स्वकान्त्या प्रत्यक्षानुश्रविकमहिमप्रार्थिनीनां प्रजानां श्रेयोमूर्तिं श्रियमशरणस्त्वां शरण्यां प्रपद्ये। आविर्भावः कलशजलधावध्वरेवापि यस्याः स्थानं यस्याः सरसिजवनं विष्णुवक्षस्थलं वा भूमा यस्या भुवनमखिलं देवि दिव्यं पदं वा स्तोकप्रज्ञैरनवधिगुणास्तूयसे सा कथं त्वं स्तोतव्यत्वं दिशति भवती देहिभिस्तूयमानां तामेव त्वामनितरगतिस्तोतुमाशं समानः सिद्धारम्भः सकलभुवनश्लाघनीयो भवेयं सेवापेक्षा तव चरणयोः श्रेयसे कस्य न स्यात्। यत्सङ्कल्पाद्भवति कमले यत्र देहिन्यमीषां जन्मस्थेमप्रलयरचना जङ्गमाजङ्गमानां तत्कल्याणं किमपि यमिनामेकलक्ष्यं समाधौ पूर्णं तेजस्फुरति भवती पादलक्षासुराङ्कं रसाङ्कं निष्प्रत्यूहप्रणयघटितं देवि नित्यानपायं विष्णुस्त्वं चेत्यनवधिगुणं द्वन्द्वमन्योन्यलक्ष्यं शेषश्चित्तं विमलमनसां मौळयश्च श्रुतीनां सम्पद्यन्ते विहरणविधौ यस्य शय्याविशेषाः। उद्देश्यत्वं जननि भजतो रुज्झितोपाधिगन्धं प्रत्यग्रूपे हविषि युवयोरेकशेषित्वयोगात् पद्मे पत्युस्तव च निगमैर्नित्यमन्विष्यमाणो नावच्छेदं भजति महिमा नर्तयन्मानसन्नः। पश्यन्तीषु श्रुतिषु परितः सूरिबृन्देन सार्धं मध्ये कृत्य त्रिगुणफलकं निर्मितस्थानभेदं विश्वाधीशप्रणयिनि सदा बिभ्रमद्यूतवृत्तौ ब्रह्मेशाद्या दधति युवयोर् अक्षसारप्रचारम्। अस्येशाना त्वमसि जगतः संश्रयन्ती मुकुन्दं लक्ष्मीः पद्मा जलधितनया विष्णुपत्नीन्दिरेति यन्नामानि श्रुतिपरिपणान्येवमावर्तयन्तो नावर्तन्ते दुरितपवनप्रेरिते जन्मचक्रे। त्वामेवाहुः कतिचिदपरे त्वत्प्रियं लोकनाथं चिन्तयन्तः कलहमलिनैः किञ्चिदुत्तीर्यमग्नैः तत्सम्प्रीत्यै विहरति हरौ सम्मुखीनां श्रुतीनां भावारूढौ भगवति युवां दम्पती दैवतं नः। आपन्नार्तिप्रशमनविधौ बद्धदीक्षस्य विष्णोः आचख्युस्त्वां प्रियसहचरीमैकमत्योपपन्नां प्रादुर्भावैरपि समतनुः प्राध्वमन्वीयसे त्वं दूरोत्क्षिप्तैरिव मधुरता दुग्धराशेस्तरङ्गैः।